मनोन्मनाय नमो मनोन्मनाय नमः। ओं धौरं कुङ्कुमभङ्गितशिथिलं व्यापाण्डमण्डस्थलं वीक्षपकटाक्षवीक्षण लसत्तमस्तकर्मोद्बलं स्निग्धं बिम्बबलाधरं कर्मसिद्धं नीलालाङ्लाकृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम्। ओं नमो भगवते रुद्राय उत्तराङ्गमुखाय नमः। ओं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। ओं व्यक्ताव्यक्तनिरूपितं च परमं अग्रेयं तस्मादुत्तरतत्त्वमक्षरमृज्ञेयं सदा योगिभिः। ॐ ओङ्कारसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चमीश्वरस्य वदनं गम्भीरादितेजोमयम्। ॐ नमो भगवते रुद्राय ऊर्ध्वाङ्गमुखाय नमः। ఓం కేశాదిపాదాన్యాసః 116 పేజీలో 6 పేజీలు పూర్తయింది. ఓం యాదే రుద్ర శివ ధనోర ఘోరాపాపకాశిని తయా నస్తన్వాచందమ యాగిరిచందా విశాఖసీః శిఖాయై నమః. శిఖని కాపాడాలి. ఓం అస్మిన్ మహత్యర్నవే ఏందరిక్షే భవాతి దేశాకం సహస్రయోజనే అవతన్వాని తన్మసి శిరసే శిరసే నమః. ओं सहस्रान् सहस्रसो ये रुद्रा अधिभूम्यां देशाकं सहस्रयोजने अवतन्वानि तन्मसि ललाटाय नमः। ओं असुन्दरक्षस्तोतो वेदिक्षदीनिद्रोणोसते नृषद्वरस्त्रोतस्त्योमचदक्षो गोजौरोदजा अद्रिजावृतं बृहते ध्रुवोर्मर्धाय नमः। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् नेत्राभ्यां नमः। ओं नमः स्रुव्याय च पद्याय च नमकाद्याय च नीव्याय च नमसूर्याय च सरस्याय च नमो नाद्याय च वैसन्ध्याय च कर्णाभ्यां नमः। ओं मानस्तोकेतनाय मानायीषुमानो गोषुमानो अस्येश्वरीर्षः वीरान्मानोर्द्रवाविद्रविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः। अवदद्यदनश्वगं सहस्राक्ष सतेषु ते निषेधसंज्ञानामुखा शिवोनश्वमना भव मुखाय नमः। ओं नीलग्रीवासिदिगन्धाः सर्व अतक्षमाचलाः देशाकं सहस्रयोजने अवतन्वानि तन्मसि कण्ठाय नमः। ओं नीलग्रीवासिदिगन्धा देवकं रुद्रावपस्थिताः देशाकं सहस्रयोजने अवतन्वानि तन्मसि उपकण्ठाय नमः। ओं नमस्ते अश्वायुधायान तदाय धृष्णवे उभाभ्यां मतते नमो बाहुभ्यां तव तन्वाने बाहुभ्यां नमः. అంటే భుజాన్ని కాపాడని బాహుభ్యాం నమః. యాతే ధర్మే దుష్టమాస్తే బభూవ దేదనుః అయాస్మాన్ విశ్వదక్వమయక్ష్మయ పరిభుజ ఉపబాహుభ్యాం నమః. పరిణో రుద్రస్య హేదుర్భ్రమక్తే పరితే కృష్ణధర్మకార దుర్మధరకాయోః నమస్తిరామగద్వదర్పమే త్రిశోకాయతనాయాయ మురయ మణిబంధాభ్యాం నమః. ओं ये तीर्थानि प्रचरन्तु सृगावन्तो निषङ्गिनः देशाकं सहस्रयोजने वतन्वानि तन्मसि हस्ताभ्यां नमः. ओं सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः. भवे भवेनादि भवे भवस्य मां भवोद्भवाय नमः. ओं अङ्गुष्ठाभ्यां नमः. ओं वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो विग्राय नमः कालाय नमः फलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रपदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः. दर्जनीभ्यां नमः. दर्जनीभ्यां नमः. घोरेभ्यो रघोरेभ्यो घोरघोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः. मध्यमाभ्यां नमः. ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्. अनामिकाभ्यां नमः. ओं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो. कनिष्ठिकाभ्यां नमः. ओं नमो शरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः. करतलकरपरिष्ठाभ्यां नमः. इति अधिकं पाठक्यते. ओं नमो वज्रिकेभ्यो देवानागं हृदयेभ्यः हृदयाय नमः. नमो गणेभ्यो गणपतिभ्यश्च वो नमः. कृष्णाय नमः. ओं नमस्तक्षभ्यो रथकाले